ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಕಾಮಧೇನು ಒಂದು ಚಮತ್ಕಾರಿ ಗೋವು ಸುರಭಿ ಅನ್ನುವುದು ಕಾಮಧೇನು ತಾಯಿಯ ಇನ್ನೊಂದು ಹೆಸರು ಕಾಮಧೇನು ತಾಯಿಯ ಈ ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ಚಮತ್ಕಾರಿ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸರ್ವದೇವರ ಮಂತ್ರ ಕೇಳಿದ ಫಲ ಸರ್ವ ಸರ್ವತೀರ್ಥಪಾನ ಮಾಡಿದ ಫಲ ಸಿಗುತ್ತದೆ ಇಷ್ಟಾತಗಳು ಈಡೇರುತ್ತವೆ ಮತ್ತು ಮನಸ್ಸಿಗೆ ನೆಮ್ಮದಿ ಸಿಗುತ್ತದೆ ಈಗ ಒಂದು ಮುಖ್ಯ ವಿಷಯವನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ ಜಗತ್ತಿನಲ್ಲಿ ಜನಸಂಖ್ಯೆ ಹೆಚ್ಚಾಗಿದೆ ಅನ್ನುವ ಒಂದು ಸಮಸ್ಯೆ ಇದೆ ಆದರೆ ಅದು ನಿಜವಲ್ಲ ಏಕೆಂದರೆ ತ್ರೇತಾಯುಗದಲ್ಲಿ ವಾನರ ಸೇನೆಯಲ್ಲಿ ಒಂದರ ಪಕ್ಕ ಎಪ್ಪತ್ತ ಎರಡು ಸೊನ್ನೆ ಹಾಕಿದ್ರೆ ಯಾವ ಸಂಖ್ಯೆ ಬರುತ್ತಿತ್ತೋ ಅಷ್ಟೊಂದು ವಾನರರಿದ್ದರು ಈಗ ಯೋಚಿಸಿ ಬರೀ ವಾನರ ಸೇನೆಯಲ್ಲೇ ಅಷ್ಟೊಂದು ವಾನರು ಇದ್ದರು ಅಂದರೆ ಆಗ ಭೂಮಿಯಲ್ಲಿ ಬೇರೆ ಜನರನ್ನು ಸೇರಿಸಿ ಎಷ್ಟು ಜನ ಇದ್ದರು ಎಂದು ಯೋಚಿಸಿ ವಿಷಯ ಏನೆಂದರೆ ಜನರು ದೇವರ ಭಕ್ತಿ ಮಾಡಿದರೆ ಮಾತ್ರ ಭೂಮಿಯಲ್ಲಿ ಜಾಗ ಇರುತ್ತದೆ ಮಳೆ ಬೆಳೆ ಸರಿಯಾದ ಸಮಯಕ್ಕೆ ಬರುತ್ತದೆ ಪಾಪ ಹೆಚ್ಚಾಗುತ್ತಾ ಹೋದ ಹಾಗೆ ಭೂದೇವಿ ಭೂಮಿಯ ವಿಸ್ತಾರವನ್ನು ಕಡಿಮೆ ಮಾಡಿಕೊಳ್ಳುತ್ತಾರೆ ಪ್ರಾಕೃತಿಕ ಅವಘಡಗಳು ಹೆಚ್ಚಾಗುತ್ತವೆ ಮತ್ತು ಭೂಮಿಯ ಜಾಗಗಳು ಸಮುದ್ರದ ನೀರಿನಲ್ಲಿ ಮುಳುಗಿ ಹೋಗುತ್ತವೆ ಫಲಸ್ವರೂಪ ಭೂಮಿಯ ಸ್ಥಳವಾಗ ಕಡಿಮೆಯಾಗುತ್ತದೆ ಮತ್ತು ಕಡಿಮೆ ಜಾಗದಲ್ಲಿ ಹೆಚ್ಚು ಜನರು ವಾಸಿಸುವ ಪರಿಸ್ಥಿತಿ ಬರುತ್ತದೆ ಈ ಕಾರಣದಿಂದಲೇ ಜನರಿಗೆ ಜನಸಂಖ್ಯೆ ಹೆಚ್ಚಾಗುತ್ತಿದೆ ಎಂದು ಅನಿಸುತ್ತದೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಆಂಜನೇಯ ದೇವರು ಕಲಿಯುಗದಲ್ಲಿ ಎಲ್ಲಿದ್ದಾರೆ ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರೀ ಸಿ ಗಂಧಮಾದನ ಪರ್ವತದಲ್ಲಿ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ ಕಾಮಧೇನು ತಾಯಿಯ ಮಗಳ ಹೆಸರೇನು ಎ ವಂದಿನಿ ಬಿ ನಂದಿನಿ ಸಿ ರಶ್ಮಿ ಡಿ ರೇಷ್ಮಾ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಡಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಇಚ್ಛಾಪೂರ್ತಿ ಕಾಮಧೇನು ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಕಾಮಧೇನವೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸವ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಸರ್ವತೀರ್ಥಮಯೀ ದೇವಿ ವೇದ ದೇವಾತ್ಮಿಕಾ ಶಿವಂ ಸುರಭೀಮ್ಯಜ್ಞಾಶ್ಚ ಜನನೀ ಮಾತರಂ ತ್ವಾ ನಮಾಮ್ಯಹಂ सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वा नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वा नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीमज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभिम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीम्यज्ञाश्च जननी मातरं त्वां नमाम्यहम् सर्वतीर्थमयीं देवी वेददेवात्मिकां शिवं सुरभीं यज्ञाश्च जननी मातरं त्वां नमाम्यहम्